गुरुभ्यो नमः। कक्षायाः आरम्भं कुर्मः। योगेन चित्तस्य पदेन वाचा मलं शरीरस्य च वैद्यकेन योपाकरोत्तं प्रवरं मुनीनां पतञ्जलिं प्राञ्जलिरानतोऽस्मि। श्रूयते खलु? आम् आचार्य, नमस्कारः आचार्य, सुप्रभातम्। अवगतं हि स्तनम्? आम् आचार्य। ह्यः किं चिन्तनं कृतम् इति वाक्यद्वयेन उक्त्वा अग्रे गच्छामि। वर्णैकदेशाः वर्णग्रहणेन गृह्यन्ते इति पक्षे दोषः दर्श्यमानः आसीत्। याता वाता इत्यादिषु अतो लोपः इत्यनेन सूत्रेण धातु अवयवस्य आकारे विद्यमानस्य अकारस्य लोपः स्यात् इति आक्षेपे कृते तप्रकरणसामर्थ्यात् न भविष्यति इति समाधानं दत्तं। तदा उच्यते अग्रे नास्ति तप्रकरणस्य अन्यदेव प्रयोजनं वर्तते तत्र सम्पूर्णस्य आकारस्य लोपः मा भूत् केवलस्य अकारस्य तावदेव लोपः भवतु इत्यतः तपरकरणं तत्र कृतं वर्तते इति उक्ते सति पुनः अग्रे तत्र उच्यते अस्तु तर्हि तपरकरणे कृते अपि तत्र परस्य अकारस्य लोपे सति पूर्वस्य अकारस्य लोपः कुतः न भवति पूर्वस्यापि अकारस्य लोपः स्यात् खलु इति चेत् नास्ति स्थानिवद्भावः भवति इति उच्यते। एतावद् उक्त्वा अग्रे पुनः आचार्याणां सूत्रमपि तत्र ज्ञापकं भवति इति सूत्रम् एकं दर्शितम्। आत्मनोपसर्गे कः इत्यत्र कित्करणं ज्ञापकम् इति तदपि न तत्र कित्करणस्य अन्यत् प्रयोजनमस्ति तुन्दशोकयोः परिमृजापनुतोः इत्यत्र अनुवृत्त्यर्थं तत्कृतम् इति उक्तम्। अतः अग्रे अन्यत् पुनः ज्ञापकं दृश्यते गापोष्टके इत्यत्र कित्करणं तर्हि ज्ञापकम् इति। तत्र पुनः प्रदीपे एकः विचारः कृतः। छन्दोगाय इत्यत्र आतो धातोः इत्यनेन सूत्रेण धातोऽवयवस्य आकारस्य लोपः प्रसङ्गः इति तस्य लोपप्रसङ्गे प्राप्ते समाधानमपि दत्तं नास्ति सः दोषः न भवति यतः तत्र सन्निपातलक्षणपरिभाषया सः दोषः वार्यते इति। तर्हि क्षम्यतां किं छन्दोगाय इति कथं तत्र दीर्घः तत्रापि सुपिचैत्रेण सूत्रेण दीर्घः न स्यात् खलु सन्निपातलक्षणपरिभाषया इति चेत् सत्यं तेन दीर्घः न भवति तत्र अपि तु कष्टाय इति निपातनात् अत्रापि दीर्घः भविष्यति इति एतावद् विचारः ह्यः कृतः वर्तते। एतावत् स्पष्टम् इति भावयामि। सत्यं खलु? अग्रे गन्तुं शक्यते। आम् आचार्य। पङ्क्तिं पठन्ति वा? एकवर्णवच्च आक्षेपवार्तिकं तथैव खलु आचार्य? हा हा आम्, आक्षेपवार्तिकम् एकवर्णवच्च भाष्यम् एकवर्णवच्च दीर्घो भवति इति वक्तव्यं। किं प्रयोजनं? वाचा तरति इति किमस्ति? द्व्यज्लक्षण खलु आचार्य? आम्, द्व्यज्लक्षण लक्षणष्ठत् मा भूत् इह वाचो निमित्तं तस्य निमित्तं संयोगोत्यात्यौ सूत्रमस्ति वा? संयोगोत्पातौ संयोगोत्पातौ आम् इति हम्म। लक्षणो यत् मा भूत् इति तावदेव। इदानीम् अग्रे इतोपि एकं वार्तिकम् आरभ्यते। यदि वर्णैकदेशाः वर्णग्रहणेन गृह्यन्ते इति उच्यते तर्हि इतोपि एकः दोषः भवति इति वदन्ति। कः दोषः इति चेत् पश्यन्तु एकारे एकारः एकः वर्णः अस्ति इदानीं तत्र एकारे अकारोऽपि अस्ति इकारोऽपि अस्ति तर्हि एकारेण अकार इकारयोः ग्रहणं भवति इति यदि उच्यते तर्हि इदानीम् अच् द्वयं जातं सत्यं खलु अकारः इकारः इति अच् द्वयमस्ति इति कृत्वा तस्य इदानीं किं स्यात् एकारे तत्र एकारे द्व्यज्त्वम् आयाति सम्यक् वा यदि एकारे द्व्यज्त्वं वर्तते इति उच्यते तर्हि तत्र इदानीम् एकारे एकस्मिन् वर्णे अच् द्वयं निमित्तीकृत्य यत् कार्यम् उच्यते तत् सर्वमपि प्राप्नोति इति दोषः। वर्णग्रहणेन एकारग्रहणेन
वर्णेकदेशाः अवयवाः गृह्यन्ते इत्यतः किं भवति अत्र इत्युक्ते एकारः यद्यपि एकः एव तथापि तत्र अकार इकार इति अवयवद्वयमस्ति इत्यतः द्व्यस्त्वम् आयाति द्व्यस्त्वमस्ति इति कृत्वा द्व्यचं निमित्तीकृत्य यद्यत् कार्यं विहितम् अष्टाध्याय्यां तत् कार्यमत्रापि स्यात् इति दोषः भवति इत्यतः एकवर्णवच्च इति वक्तव्यम् इति वार्तिकम् आरभ्यते दीर्घः यः सः एकवर्णवद् भवति दीर्घः अर्थात् सन्धिवर्णाः अत्र गृह्यन्ते तर्हि यः दीर्घः एकारः सः एकवर्णवद् भवति इति वक्तव्यं न तु तत्र अद्वयत्वं नास्ति अपि तु सः एकः एव वर्णः इति वक्तव्यं भवति इति दोषः अवगतं वा वार्तिकस्य अर्थः अवगतः वा आम् आम् कुतः एवं कुतः वक्तव्यं किं प्रयोजनम् यः दीर्घः अच सः एकवर्णवद् भवति इति वक्तव्यम् इति उक्तं सम्यक् तेन किं कुत्रापि दोषः अस्ति वा इति चेत् सत्यम् एकः दोषः भवति कुत्र इत्युक्ते वाचा तरति इति वाचिकः इति रूपं तत्र नौ द्व्यचष्ठन् इति एकं सूत्रमस्ति नौ शब्दात् पुनः अच् द्वयं यत्र अस्ति तस्मात् ष्ठन् प्रत्ययः विधीयते वाक् इति शब्दः आकारः अस्ति तत्र आकारे अकारद्वयमस्ति सम्यक् तर्हि अच् द्वयं वर्तते इत्यतः द्व्यस्त्वात् नौ द्व्यचष्ठन् इत्यनेन सूत्रेण किं स्यात् ष्ठन् प्रत्ययः स्यात् परन्तु अत्र ष्ठन् प्रत्ययः न इष्टः सम्यक् वा अतः तद् मा भूत् इति कृत्वा किं कर्तव्यम् एकवर्णवच्च इति वक्तव्यं तदा आकारः यः अस्ति सः एकः एव न तु तत्र अकारद्वयं नाम द्व्यस्त्वेन तस्य ग्रहणं न भवति अपि तु एकवर्णः इत्येव गृह्यते इत्यतः द्व्यस्त्वाभावात् ष्ठन् प्रत्ययः न सिद्ध्यति सम्यक् वा एवमेव इतोपि एकः दोषः दर्श्यते वाचः निमित्तम् इत्यर्थे वाचः निमित्तम् इति अर्थे तत्र तस्य निमित्तं संयोगोत्पातौ इत्यर्थे वा एकं सूत्रमस्ति किं गोद्व्यचो संख्यापरिमाण अश्वादेर्यत् इति एकं सूत्रम् तस्य निमित्तं संयोगोत्पातौ इति तत्र अनुवर्तते तर्हि गोद्व्यचो संख्यापरिमाण अश्वादेर्यत् इत्यनेन सूत्रेण गोशब्दात् पुनश्च द्व्यचः ये सन्ति धातवः तस्मात् यत् प्रत्ययः विधीयते तर्हि अत्र प्रकृते इदानीं वाचः निमित्तं संयोगोत्पातौ इत्यर्थे यत् प्रत्ययः स्यात् किमर्थम् इति चेत् अत्र अच् द्वयमस्ति इति कृत्वा सम्यक् अतः तदा किं रूपं स्यात् इति चेत् वाच्यम् इति रूपं स्यात् तु न इष्टम् इति कृत्वा किं क्रियते एकवर्णवच्च इति वार्तिकम् उच्यते तेन च अत्र किमस्ति आकारः एकः एव एकत्वेनैव तस्य ग्रहणं भवति इति कृत्वा द्वयत्वं नास्ति द्वयत्वाभावात् ष्ठन् प्रत्ययोऽपि नास्ति यत् प्रत्ययोऽपि नास्ति सम्यक् वा आम् आचार्य किन्तु एवमेव परिस्थितिः तु अन्यत्रापि आगन्तुं शक्नोति खलु अत्र वयम् आकारस्य उच्चारणं कुर्मः तर्हि एवमेवं सर्वत्र शक्यते सत्यम् इदम् उदाहरणं केवलम् उच्यमानमस्ति आम् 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 अस्तु आचार्य अन्यत्रापि दोषाः भवितुमर्हन्ति एवमेव एकवारं पङ्क्तिं पठामि एकवर्णवच्च दीर्घो भवति इति वक्तव्यं किं प्रयोजनं वाचा तरति इति द्व्यजलक्षणः ठन्माभूदिति यः वाचो निमित्तं तस्य निमित्तं संयोगोत्पातो इति द्व्यजलक्षणः यत् मा भूत् इति सम्यक् आम् आचार्य प्रदीपं पठन्ति वा प्रदीपः एकवर्णवत् इति अवयवसङ्ख्या आश्रयणेन वाक्शब्दस्य द्व्यच्त्वात् निमित्तं कार्यं प्राप्नोति इति एकवर्णवत् इति अतिदेशः क्रियते इदानीं
आकारे अवयवद्वयमस्ति इति कृत्वा अवयवसङ्ख्यामादाय वाक् शब्दस्य द्व्यस्त्वं वक्तुं शक्यते। अतः अवयवसङ्ख्याश्रयेण तत्र वाक् शब्दस्य द्व्यस्त्वम् आदाय द्व्यचं निमित्तीकृत्य तत्र इदानीं कार्यं प्राप्नोति इत्यतः एकवर्णवच्च इति अतिदेशः कर्तव्यः भवति इति प्रतिपकारस्य आशयः। अवयवसङ्ख्याश्रयणेन वाक् शब्दस्य द्व्यस्त्वात् वाक् शब्दस्य द्व्यस्त्वं कथम् इति चेत् अवयवसङ्ख्यामादाय आकारे अकारद्वयम् अस्ति इति कृत्वा अवयवद्वयं तर्हि अवयवसङ्ख्यामादाय तस्य द्व्यस्त्वात् द्व्यचं निमित्तीकृत्य यत् कार्यम् उक्तं तदत्र प्राप्नोति अतः एकवर्णवत् इति अतिदेशः कर्तव्यः भवति इति प्रतिपकाराणाम् आशयः। सम्यक्? आचार्य अत्र आतिदेशः कथम् आचार्य एकवर्ण तु आ इति एकवर्ण एव स्वीकुर्मः चेत् पुनश्च आतिदेश कथम्? वस्तुतः तु तत्र अवयवमादाय वर्णद्वयं खलु। वर्णग्रहणेन आकारग्रहणेन वर्णैकदेशाः अकारयोः अपि ग्रहणं भवति चेत् सः एकः एव वर्णः न अस्तु तथापि सः एकः वर्णः इति वक्तव्यं भवति अतः सः आतिदेशः एव खलु जातः। आमां तर्हि वर्णद्वयं तस्य एकवर्ण इति मत्वा तत्र आतिदेशः कृतम्। आम् एवम् एवम्। अग्रे अग्रे पठन्ति वा? आक्षेपबाधकभाष्यम् अत्र अपि गौ गो नौ ग्रहणं ज्ञापकं गो नौ ग्रहणं ज्ञापकं दीर्घे द्वयलक्षणः विधिर्न भवति इति। सम्यक्। इदानीं पुनः किमुच्यमानं तदेव दीर्घे किं न भवति द्व्यचं निमित्तीकृत्य यत् कार्यं विहितं तद् न भवति इत्यत्र ज्ञापकं किञ्चित् दर्श्यते। किं ज्ञापकम् इति चेत् सूत्रे गो अनन्तरं नौ इति यद् ग्रहणं कृतं तदेव ज्ञापकं भवति। कथं ज्ञापकं स्यात् वक्तुं शक्यते वा? वाच् इति अस्ति वा आचार्य गो गो नौ कुत्रापि श्रुतमस्ति किन्तु इदानीं न स्मरामि। सूत्रे एव अस्ति कथं ज्ञापकत्वं वक्तुं शक्नुमः इति तत्र सूत्रे अस्ति गो द्व्यचो गो द्व्यचः असंख्यापरिमाण अश्वादेर्यत इति सूत्रम्। गो शब्दे अपि तु अच् द्वयम् अस्ति खलु आचार्य? सम्यक् खलु? तर्हि अकार उकार अस्ति तर्हि तत्र अपि आतिदेश करणीयम् इति अस्ति। सम्यक्। नौ द्व्यचष्ठन् गो द्व्यचः किं गो द्व्यचः असंख्यापरिमाण अश्वादेर्यत इति सूत्रे किं कृतमस्ति गौ अनन्तरं क्षम्यतां गो अनन्तरं नौ इति पृथक् शब्दग्रहणं कृतम्। सत्यं वस्तुतः तत्र उभयत्रापि अच् द्वयम् अस्ति खलु यदि अवयवयोः ग्रहणं क्रियते। सत्यं खलु? आम्। तर्हि तत्र द्व्यचः इति शब्देनैव उभयत्रापि कार्यं साधयितुं शक्यते स्म तथापि पुनः सूत्रे किमर्थं पृथक् ग्रहणं कर्तव्यम्? गो नौ इति शब्दयोः व्यर्थं स्यात्। व्यर्थं सत् किं ज्ञापयति दीर्घे द्व्यजलक्षणं कार्यं न भवति अतः अत्र पुनः पृथक् किं कृतं ग्रहणं कृतम् इति ज्ञापयति। पृथक् ग्रहण सामर्थ्यादेव ज्ञायते दीर्घे न भवति द्व्यचं निमित्तीकृत्य यत् कार्यं विहितं तद् न भवति इति ज्ञापयति। अन्यथा सूत्रे गो इति शब्दस्यापि ग्रहणं न अपेक्षितमासीत् नौ इति शब्दस्यापि ग्रहणं न अपेक्षितमासीत्। उभयत्रापि अच्द्वयमस्ति इति कृत्वा द्व्यचः इति दलेनैव उभयत्रापि ष्ठन् पुनश्च यत् प्रत्ययः साधयितुं शक्यते स्म। स्पष्टम्? आमाचार्य तर्हि गो तथा च नौ इति उक्तत्वात् तत्र ज्ञापकमस्ति यत् अतिदेश एक एव वर्णः स्वीकरणीयम्। एक एव वर्णः स्वीकर्तव्यः इत्यपेक्षयापि दीर्घवर्णेषु द्व्यचं निमित्तीकृत्य यत् कार्यमुक्तं तद् न भवति इति ज्ञाप्यमानम्। एकारादिषु यद्यपि अवयवाः सन्ति तथापि तत्र किं न भवति सः वर्णः एकः एव
तत्र वयं द्व्यस्त्वम् इति वक्तुं न शक्नुमः। द्व्यचं निमित्तीकृत्य कार्यं तत्र किमपि कर्तुं न शक्नुमः इति ज्ञाप्यमानं। आम् आचार्य, अवगतम्। स्पष्टमिति भावयामि। तत्र इतः परं प्रदीपकाराः किं वदन्ति इदं ज्ञायते इति अहं भावयामि। बाधः भवति खलु, तत्र पक्षद्वयमस्ति। बाध्यसामान्यचिन्तापक्षः इति एकः पक्षः, इतोपि एकः पक्षः बाध्यविशेषचिन्तापक्षः इति। इदं ज्ञायते वा? न ज्ञायते। बाध्यबाधकभावः वा? तदेव बाध्यबाधकभावः बाधकभावः यः वर्तते सः द्विधा भवति। कथम् इत्युक्ते एकं तु सामान्येन बाधः उच्यते, इतोपि एकं विशेषेण बाधः उच्यते। तत्र पश्यन्तु, यथा इदानीम् अत्र प्रकृते अस्माभिः किम् उक्तम् इत्युक्ते द्व्यचं निमित्तीकृत्य केवलम् अत्र इदानीं ष्ठन् प्रत्ययस्य अथवा तु यत् प्रत्ययस्य विषये चिन्तनं क्रियमाणम् आसीत् अस्माभिः। तर्हि अनेन तावदेव ज्ञाप्यते वा इदानीम् अत्र गो अनन्तरं नौ इति शब्दाभ्यां केवलम् अत्र ष्ठन् प्रत्ययः पुनश्च यत् प्रत्ययः न भवति इति केवलम् अनेन ज्ञाप्यमानं वा इत्युक्ते न। तर्हि किम् इत्युक्ते अन्यत्र सर्वत्रापि कुत्रापि कार्यं न भवति इति ज्ञाप्यमानम्। इत्युक्ते अवयवाश्रितं कार्यं यद्यत् कार्यमस्ति तत् सर्वमपि न भवति इति सामान्यः पक्षः उच्यमानः अस्ति। विशेषेण केवलं यत् प्रत्ययस्य अथवा तु ष्ठन् प्रत्ययस्य तावदेव बाधः न, सामान्यतया बाधः उच्यमानः अस्ति। अर्थात् सर्वमपि यद्यत् कार्यं प्राप्नोति तत् सर्वमपि न भवति इति बाधः उच्यमानः अस्ति अत्र। सामान्यपक्षः इत्युक्ते सर्वस्यापि बाधः इत्यर्थः। विशेषः नाम कस्यचित् एकस्य कार्यस्य यदि बाधः उच्यते चेत् सः विशेषपक्षः भवति। ज्ञातं वा? विशेषकार्यं तत् किञ्चित् न ज्ञातम् यथा आचार्य। इदानीम् अत्र प्रकृते इदानीं स्वीकुर्मः चेत् केवलं किं यत् प्रत्ययस्य पुनश्च ष्ठन् प्रत्ययस्य केवलं बाधः उच्यते चेत् अयं विशेषपक्षः भवति। तत् त्यक्त्वा तर्हि अन्यद्यद् अस्तु, अवयवम् आदाय कार्यं प्राप्नोति तत् सर्वं भवति इत्यर्थः। तर्हि आम् अवगतम्। सम्यक् वा? परन्तु अत्र इदानीं विशेषपक्षः न उच्यमानः। अत्र तु सामान्येन बाधः उच्यमानः वर्तते। तेन किं ज्ञाप्यते इत्युक्ते वर्णावयवम् आदाय यद्यत् कार्यं प्राप्तं तत् सर्वमपि अनेन निषिध्यते। इदानीं यथा अग्ने एहि इति वर्तते। अग्ने एहि इत्यत्र एकारे अकारः अपि अवयवः अस्ति खलु। एहि इत्यत्र एकारः वर्तते। अग्ने एहि इति एकारे अकारः अवयवः अस्ति। तर्हि अति परे किं वक्तुं शक्यते? एकारात् परे एकार, एकारात् परे एकार वा किम् आचार्य? न, अग्ने एहि इति स्थिते हा हा एहि इत्यत्र एकारे अकारः अवयवः अस्ति। आम्। तर्हि अकारः अत्वर्णः। तर्हि अति परे किं कार्यं वक्तुं शक्यते? अग्ने इति अस्ति खलु एकार, तर्हि एचो एवयावः एङः पदान्तादति ओ एङ्गपदान्तदति वा? आमाम् आमाम्, इति एङ्गपदान्तदति सूत्रेण अत्र। अतिपरे पूर्वरूपम् एकादेशः स्यात् सत्यम्। आम् परन्तु अत्र तस्यापि बाधः उच्यते इति कृत्वा तत्र न भवति। इतः अत्र सामान्य बाधकचिन्तापक्षः उच्यमानः वर्तते। तेन च अवयवमादाय यद्यत् कार्यम् उक्तं तत् सर्वमपि बाध्यते। स्पष्टम्? आम् आचार्य। अहमेकवारं पङ्क्तिं पठामि, पश्यन्तु। हा, प्रश्नः अस्ति वा? न अत्रापि गोनौ ग्रहणं ज्ञापकं दीर्घे द्व्यजलक्षणः विधिः न भवति इति। प्रदीपः गोनौ ग्रहणं ज्ञापकम् इति सामान्येन ज्ञापकं वर्णावयव आश्रयकार्याभावस्य इति अग्ने एहि इत्यादौ एङः पदान्तादति इत्यादि न भवति। अत्र इदानीं यत् ज्ञापकम् उच्यमानं
तज्ज्ञापकं किं सामान्येन उच्यमानमस्ति इति कृत्वा सर्वस्यापि बाधः भवति, न तु अत्र विशेषपक्षः अत्र न आश्रयमाणः। सम्यक्? आम्, सामान्यपक्ष विशेषपक्ष न। एवम्, अत्र सामान्यपक्षः आश्रयते, विशेषपक्षः न। यदि विशेषपक्षस्य आश्रयणं स्यात् तर्हि अत्र केवलं यत् प्रत्ययस्य पुनश्च ष्ठन् प्रत्ययस्य तावदेव बाधः स्यात्, परन्तु तथा तु नास्ति। सर्वमपि यद्यत् कार्यं प्राप्तं सर्वमपि अनेन बाध्यते। स्पष्टम्? इतः परम् एतावत्पर्यन्तं वस्तुतः वर्णैकदेशाः वर्णग्रहणेन गृह्यन्ते इति यदि स्वीक्रियते, वर्णग्रहणपक्षः यदि आश्रीयते तर्हि बहवः दोषाः भवन्ति इति दोषाः दर्शिताः। तत्र तत्र पुनः परिहाराः अपि उक्ताः सन्ति। तथापि इतः परम् एकः परिहारः उच्यते। सः परिहारः सर्वस्यापि आक्षेपस्य परिहारः भविष्यति। अन्तिमः इतः परम् अयं परिहारः भवति। स च परिहारः यः सः सर्वेषामपि वर्णैकदेशाः वर्णग्रहणेन गृह्यन्ते इति पक्षे ये ये दोषाः दर्शिताः तेषां सर्वेषामपि दोषाणां परिहारः भविष्यति। सम्यक्? तद्वक्तुम् अग्रे वार्तिकमारभ्यते। अयं तु सर्वेषामेव परिहारः इति तत्र प्रतिज्ञां कृत्वा नाव्यपवृत्तस्य अवयवस्य तद्विधिः यथा द्रव्येषु इति वार्तिकमारभ्यते। भवतु, अद्य मास्तु, तत् श्वः पठामः, यतः दीर्घमस्ति, आरम्भः भवति चेत् पुनः न समाप्यते। अतः अद्य एतावत् भवतु। अत्र किमपि प्रष्टव्यमस्ति चेत् प्रष्टुं शक्यते, अन्यथा समापयामः। आचार्य, अत्र केवल एका एव अत्र किं वदामः, एकवर्णवत् इति एव एका एव अत्र शङ्का अस्ति खलु? इत्युक्ते तेषाम् आक्षेप अस्ति, अन्यत् किमपि भवितुं न अर्हति वा इति? इत्युक्ते न अवगतः प्रश्नः। इत्युक्ते केवल एकवर्णवत् च इति एव अत्र आक्षेप सर्व अस्ति, एकारे अकार इकार, तर्हि अन्य किमपि शङ्का नास्ति इति वा? एतावत्पर्यन्तं पूर्वम् अस्माभिः दृष्टाः खलु दोषाः? हा, तत्र दृष्टा, किन्तु अत्र एकवर्णवत् इत्यनेन तावदेव नास्ति नास्ति, सर्वेषामपि आदितः वर्णैकदेशाः वर्णग्रहणेन गृह्यन्ते इति यदारब्धम्, तत्र वस्तुतः अस्माभिः पश्यन्तु, दीर्घे ह्रस्वमिति प्रतिषेधः वक्तव्यः इति एकः आक्षेपः उक्तः। पुनश्च वर्णैकदेशाः वर्णग्रहणेन गृह्यन्ते चेत् समानाक्षरमिति प्रतिषेधः वक्तव्यः भवति। अनन्तरम् अयं तृतीयः दोषः, एकवर्णवच्च इति। तत्र वस्तुतः तत्र तत्र परिहाराः अपि दर्शिताः, परन्तु किम् इत्युक्ते सः आक्षेपः एव भवितुं नार्हति इति इदानीम् एकेन समाधानेन साध्यते। आमां, तर्हि सर्वेषाम् एकः एव परिहारः। एवं, सर्वेषां त्रयाणामपि दोषाणाम् एकः परिहारः इदानीम् उच्यते। तत्र तत्र प्रत्येकस्यापि परिहारः उक्तः, तथापि अत्र इदानीम् एकः परिहारः उच्यते येन सर्वेपि दोषाः वारिताः भवन्ति। अस्तु आचार्य। अस्तु, तर्हि अद्य समापयामः। योगेन चित्तस्य पदेन वाचां मलं शरीरस्य च वैद्यकेन योपाकरोत् प्रवरं मुनीनां पतञ्जलिं प्राञ्जलिरानतोऽस्मि। अस्तु, सर्वेभ्यः धन्यवादाः। पुनः मिलामः। धन्यवादः। धन्यवादः आचार्य। नमस्कारः आचार्य। शुभदिनम्। नमस्ते।